श्री सीताराम स्तोत्रम् अयोध्यापुर नेतारं मिथिलापुर नायिकां राघवानमलंकारं वैदेहानमलंक्रियां रघूनां कुलदीपंच निमीनां कुलदीपिकां सूर्यवंश समुद्भूतं सोमवंश समुद्भवां पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः वसिष्ठानुमताचारं शतानन्दमतानुगां कौसल्यागर्भसम्भूतं वेदिगर्भोदितां स्वयं पुण्डरीकविशालाक्षं स्फुरदिन्धीवरेक्षणां चन्द्रकान्ताननाम्भोजं चन्द्रबिम्बोपमाननां मत्तमातङ्गगमनं मत्तहंसवधूगतां चन्दनार्द्रभुजामध्यं कुङ्कुमार्द्रकुचस्थलीं चापालङ्कृतहस्ताब्जं पद्मालङ्कृतपाणिकां शरणागतगोप्तारं प्रणिपादप्रसादिकां कालमेघनिभं रामं कार्तास्वरसमप्रभां दिव्यसिंहासनासीनं दिव्यस्रग्वस्त्रभूषणां अनुक्षणं कटाक्षाभ्याम् अन्योन्येक्षणकाङ्क्षिणौ अन्योन्यस्सदृशाकारौ त्रैलोक्यगृहदम्पती इमौ युवां प्रणाम्याहं भजां यद्यकृतार्थताम् अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्धधाः एवं श्रीरामचन्द्रस्य जानक्याश्च विशेषतः कृतं हनुमता पुण्यं स्तोत्रं सद्यो विमुक्तिधं यः पठेत् प्रातरुत्थायः सर्वान् कामानवाप्नुयात् इति श्री हनुमत्कृत सीतारामस्तोत्रम्। If you like our videos, please like, share, comment and subscribe. Thank you.